ॐ श्रीगुरुभ्यो नमः। हरिः ॐ। गणानां त्वा गणपतिगुं हवामहे कविं कवीनामुपमश्रवस्तमम्। ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनः शृण्वन्नोतिभिः सेदसादनम्। श्रीविघ्नेश्वराय नमः। सोमो वा एतस्य राज्यमादत्ते। यो राजा सन्राज्यो वा सोमेन यजते। देवसुवामेतानि हवीगुंषि भवन्ति। एतावन्तो वै देवानागुं सवाः। तदेवास्मै सवान् प्रयच्छन्ति। तदेनं पुनः सुवन्ते राज्याय। देवसो राजा भवति।